श्रीगुरुभ्यो नमः। हरि ओम। मो गररु रररुं मों मो गररुस्ते तेररुं मों मो गररुस्ते अररुस्ते तेररु रररुस्ते दिवं दिवं तेररु रररुस्ते दिवं ते दिवं दिवं ते दिवं मा दिवं ते दिवं मा दिवं दिवं मा स्कान् मा दिवं मा स्कान् स्कान् मा स्कान् वसवो वसवस्कान् मा स्कान् वसवः स्कान् वसवो वसवस्कान् स्कान् वसवस्त्वा वसवस्कान् स्कान् वसवस्त्वा वसवस्त्वा वसवो परिपरित्वा वसवो वसवस्त्वा परि त्वा परिगृह्णन्तु गृह्णन्तु परित्वा परिगृह्णन्तु परिगृह्णन्तु गृह्णन्तु परिगृह्णन्तु गायत्रेण गृह्णन्तु परिगृह्णन्तु गायत्रेण गृह्णन्तु गायत्रेण गृह्णन्तु गायत्रेण छन्दसा गायत्रेण गृह्णन्तु गायत्रेण छन्दसा गायत्रेण छन्दसा रुद्राश्छन्दसा गायत्रेण छन्दसा रुद्राः छन्दसा रुद्राश्छन्दसा रुद्रास्त्वा रुद्राश्छन्दसा रुद्रास्त्वा रुद्रास्त्वा परिपरित्वा रुद्रास्त्वा परिपरित्वा परिगृह्णन्तु परित्वा परिगृह्णन्तु परिगृह्णन्तु त्रेष्टुभेन गृह्णन्तु परिगृह्णन्तु त्रेष्टुभेन गृह्णन्तु त्रेष्टुभेन छन्दसा त्रेष्टुभेन गृह्णन्तु त्रेष्टुभेन छन्दसा त्रेष्टुभेन छन्दसादित्याश्छन्दसा त्रेष्टुभेन छन्दसादित्याः छन्दसादित्याश्छन्दसादित्यास्त्वा आदित्यास्त्वा परिपरित्वा परिपरित्वा परिगृह्णन्तु परित्वा परिगृह्णन्तु जागतेन गृह्णन्तु परिगृह्णन्तु जागतेन गृह्णन्तु जागतेन छन्दसा जागतेन गृह्णन्तु जागतेन छन्दसा जागतेन छन्दसा देवस्य छन्दसा जागतेन छन्दसा देवस्य छन्दसा देवस्य सवितुर्देवस्य छन्दसा देवस्य सवितुः देवस्य सवितुः सवे सवितुर्देवस्य सवे कर्म सवे सवितुः कर्म सवे कर्म कृण्वन्ति कर्म सवे कर्म कृण्वन्ति कर्म कृण्वन्ति वेधसो कृण्वन्ति कर्म कृण्वन्ति वेधसः कृण्वन्ति वेधसो कृण्वन्ति वेधस रथमृतं वेधस कृण्वन्ति वेधस रथमृतं वेधसो रथमस्य वेधसो रथमसि ऋतमस्य ऋतसदनमस्य ऋतसदनम् अस्यर्तसदनमस्य ऋतसदनमसि ऋतसदनमस्य ऋतसदनमृतसदनमस्यर्तश्रीः ऋतसदनमित्यर्तसदनम् अस्यर्तश्रीरस्य श्रुतश्रीरस्य ऋतश्रीरस्य धाधा अस्य ऋतश्रीरसिधाः ऋतश्रीरित्यर्तश्रीः असि धाधा अस्य सिधा अस्य सिधा अस्य सिधा असि धा अस्य सिधा धा असि स्वधा सिधा धा असि स्वधा अस्य स्वधा अस्य स्वधा असि स्वधा अस्य स्वधा अस्युर्व्यूर्व्यस्य स्वधा अस्युर्वे स्वधेति स्वधा अस्युर्व्यूर्व्यस्य स्युर्वे च चौर्व्यस्य स्युर्वे च उर्वे च चौर्व्युर्वे चास्यसि चौर्व्युर्वे चासि चास्यसि चासि वस्वेऽस्यसि चासि वस्वे असि वस्वेऽस्यस्य शिवस्वे च वस्व्यस्य शिवस्वे च वस्वे चास्यसि च वस्वे चासि चास्यसि चासि पुरासि चासि पुरा असि पुरासि पुरा क्रोरस्य पुरासि पुरा क्रोरस्य पुरा क्रोरस्य विसर्भः क्रोरस्य पुरा क्रोरस्य विसर्भः क्रोरस्य विसर्भः क्रोरस्य विसर्भः विरप्शन विसर्भः क्रोरस्य विसर्भः विरप्शन विसर्भः दादायो दादाय विरप्शन विसर्भः विरप्शन दादाय विसर्प इति विसर्भः विरप्शन दादायो दादाय विरप्शन दादाय प्रथमें दादाय विरप्शन दादाय प्रथमें
रप्षन्निति वीरप्षन् उदादाय पृथिवीं उदादायो दादाय पृथिवीं जीरदानः पृथिवीं उदादायो दादाय पृथिवीं जीरदानः उदादायेत्युत आदाय पृथिवीं जीरदानः पृथिवीं जीरदानुर्यां जीरदानः पृथिवीं जीरदानुर्यां जीरदानुर्यामैरयन्नैरयनयां जीरदानुर्यामैरयन् जीरदानुरिति जीरदानुः यामैरयन्नैरयनयामैरयन् चन्द्रमस्यैरयनयामैरयन् चन्द्रमसि ऐरयन् चन्द्रमस्यैरयन्नैरयन् चन्द्रमसि स्वधाभिश्चन्द्रमस्यैरयन्नैरयन् चन्द्रमसि स्वधाभिः चन्द्रमसि स्वधाभिस्तागस्तां चन्द्रमसि स्वधाभिस्तां स्वधाभिस्तां धीरासस्तां स्वधाभिस्तां धीरासः तां धीरासस्तागस्तां धीरासो अनदृश्य धीरासस्तागस्तां धीरासो अनदृश्य धीरासो अनदृश्य यजन्ते नदृश्य धीरासो अनदृश्य यजन्ते नदृश्य यजन्ते अनदृश्येत्य नोदृश्य यजन्त इति यजन्ते हरिः ओम।